नमः सवित्रे द्वाराय विमुक्तेः सिततेजसे ऋग्यजुस्सामभूताय त्रयीधामवते नमः। చెప్పండి नमः सवित्रे द्वाराय नमः सवित्रे द्वाराय विमुक्ते स्थिततेजसे ते स्थिततेजसे ऋग्यजुस्सामभूताय ऋग्यजुस्सामभूताय त्रयीधामवते नमः। त्रयीधामवते नमः। नमोऽग्निशोमभूताय नमोऽग्निशोमभूताय जगतः कारणात्मने जगतः कारणात्मने भास्कराय परं तेजः भास्कराय परं तेजः सौषुम्नमुरुबिभ्रते सौषुम्नमुरुबिभ्रते कलाकाष्ठानिमेषादि कलाकाष्ठानिमेषादि कालज्ञानात्मने नमः। कालज्ञानात्मने नमः। ध्येयाय विष्णुरूपाय ध्येयाय विष्णुरूपाय परमाक्षररूपिणे परमाक्षररूपिणे बिभर्ति यः सुरगणान् बिभर्ति यः सुरगणान् आप्यायेन्दुं स्वरश्मिभिः आप्यायेन्दुं स्वरश्मिभिः सुधामृतेन च पितॄन् सुधामृतेन च पितॄन् तस्मै तृप्तात्मने नमः। तस्मै तृप्तात्मने नमः। हिमाम्बुघर्मवृष्टीनां हिमाम्बुघर्मवृष्टीनां कर्ता हर्ता च यः प्रभुः कर्ता हर्ता च यः प्रभुः तस्मै त्रिकालरूपाय तस्मै त्रिकालरूपाय नमः सूर्याय वेधसे नमः सूर्याय वेधसे यो हन्ति तिमिराण्येकः यो हन्ति तिमिराण्येकः जगतोऽस्य जगत्पतिः जगतोऽस्य जगत्पतिः सत्त्वधामधरो देवो सत्त्वधामधरो देवो नमस्तस्मै विवस्वते नमस्तस्मै विवस्वते सत्कर्मयोग्यो न जनो सत्कर्मयोग्यो न जनो नैवापशौचकारणम् नैवापशौचकारणम् यस्मिन्ननुदिते तस्मै यस्मिन्ननुदिते तस्मै नमो देवाय वेधसे नमो देवाय वेधसे स्पृष्टो यदं शुभिर्लोकः पृष्टो यदं शुभिर्लोकः क्रियायोग्योऽभिजायते क्रियायोग्योऽभिजायते पवित्रता कारणाय पवित्रता कारणाय तस्मै शुद्धात्मने नमः। तस्मै शुद्धात्मने नमः। नमः सवित्रे सूर्याय नमः सवित्रे सूर्याय भास्कराय विवस्वते भास्कराय विवस्वते आदित्यायादिभूताय आदित्यायादिभूताय देवादीनां नमो नमः। देवादीनां नमो नमः। हिरण्मयं रथं यस्य हिरण्मयं रथं यस्य केतवो मृतवाजिनः केतवो मृतवाजिनः वहन्ति भुवनालोकि वहन्ति भुवनालोकी चक्षुषं तं नमाम्यहम्। चक्षुषं तं नमाम्यहम्। जय बोलो श्री सूर्यनारायण स्वामी की जय।